श्रीमद्वाल्मीकिरामायणं युद्धकाण्डम् एकविंशः सर्गः ततः सागरवेलायां दर्भानास्तीर्य राघवः अञ्जलिं प्राङ्क्षुक प्राङ्मुखः कृत्वा प्रतिशिष्ये महोददेः बाहुं भुजङ्गभोगाभम् उपधायारी सूदन जात रूपमये शैव भूषण भूषित सदा मणिकांचन केयूरम उक्ता प्रवरभूषणैः प्रवर भुजैः परमनारीणाम् ना, अभिमृष्टम् अनेकधा चन्दना गुरुभिश्चैव पुरस्तादभिश्च सेवितं प्रकाशैश्च चन्दनैरुप शोभितम् शयनीतोत्तमाङ्गेन सीताया शोभितं पुरा तक्षकस्येव सम्भोगं गङ्गाजलनिषेवितं संयुगे युगसङ्काशं शत्रूणां शोकवर्धनं सुहृदां नन्दनं दीर्घं सागरान्तव्यमाय पार्श्व पाश्रयम् अस्यता च पुनः सव्यम् अध्याय वचं दक्षिणो दक्षिणं बाहुं महापरिगसन्निभम् गोसहस्रप्रदातारुपदा ह्युपदाय पादा, भुजं महत् अद्य मे तरणं वात मरणं सागरस्य वा इति रामोद्धृतिं कृत्वा महाबाहुर्महो अधिशिष्ये च विधिवत् तत्र स्थितो मुनिः तस्य रामस्य सुप्तस्य कुशास्तीर्णे महितले नियमादप्रमत्तस्य निशास्तिस्रो अभिजग्मतुः सत्रि रात्रि शितस्तत्र न धर्मवत्सलह धर्मवत्सलः उपासत तदा रामः न च दर्शयते रूपं मन्दो रामस्य सागरः प्रयतेनापि रामेण यथार्हमभि पूजितः समुद्रस्य ततः क्रुद्धो रामो रक्तान्तलोचनः समीपस्तम् उवाचेदं लक्ष्मणं शुभलक्षणम् अवलेपः समुद्रस्य न दर्शयति स स्वयं प्रशमशमा चैव आर्जवम् प्रियवादिता असामर्थ्यफला ह्येते निर्गुणेषु सतां गुणाः आत्मप्रशंसिनं दुष्टं दृष्टं विपरिग धावकं सर्वत्रोत् स्मृ सृष्ट दण्डं च लोकसत्कुरुते नरं न साम्ना शक्यते कीर्तिर्नसां नाशक्यते यशः प्राप्तुं लक्ष्मणलोकेऽस्मिन् द्वयो वा रणमूर्धनि अद्य मद्भानानिर्भिग्न भा, निर्भ निरुद्ध तोयम् सौमित्रे प्लवद् बिपश्य सर्वतः भो, भोगिनां पश्य भोगानी मया भिन्नानि लक्ष्मण महाभोगानि मत्स्यानां करिनां च करानीह सशङ्क शु शुक्ति uh, का जा शुक्ति का समीना समीना मकरम तथा अध्यस युद्धे न महता समुद्रम परिशोषते क्षमया ही समायुक्तम मामयम मकरालयम असमर्थम विजानाति दीक्षमा मी दृशे जने न दर्शयति सांना सागरो सागरोपत्म चापमान सौमित्रे शराश्शीम समुद्रम शोषिषा पद्यां यां तो अल् अद्या क्षोभ्यपि क्रुद्धः क्षोभयिष्यामि सागरं अ, वेला सुकृतमर्यादं सहस्रोर्मिसमाकुलं निर्यव निर्यर्वादं करिष्यामि सायकैर्वरुणालयं महानवं क्षोभयिष्ये महादानवसङ्कुलम् धनुष्पाणी क्रोध मे क्रोध विस्पारी रे दुर्धशो युगाताव ज्वलन संपीड्य चनुर्घोरम कंपयि जन जन जगद मुमोच विक्षि विशिखाग्रा वज्रा

आघूर्णित तरङ्गैश्च तरङ्गैः सम्भ्रान्तोरगतोगराक्षसः उद् उद् उद्वर्तितमहाग्राघः सघोषो वरुणालयः तत, ततस्तु तं राघवमुग्र मुग्रवेगे प्रकर्षमानं धनुरप्रेयं अप्रमेयं ततस्तु तं रा प्रकर्षमानं धनुरप्रमेयं सौमित्रिरूप सौमित्रिरुप्तरुपत्यश्वसन्तं मामेदि चोक्त्वा धनुरालम्बे एतद्विनापि हृद देस्तवाद्य सम्पत्स्त सम्पत्स्यते वीरतमस्य कार्यं भवद्विधा क्रोधवशं न यान्ति दीर्घं भवान् पश्यतु साधु वृत्तम् अन्तर्हितैश्चापि अ रक्तरिक्षे ततान्तरिक्षे ब्रह्मर्षिभिश्चैव सुरं विभिश्च शुरा विभिक्ष शब्द एकमी अष्ट मूव मा मे ती महताेण इशे श्रीमद् राये वाल्मीक आदि का्य युद्धकांडे एक, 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 एक सर्ग